वीर्यकालयोः आत्मनस्यामि हस्तयोः रजनस्यामुखे आत्मनस्यामि स्नापयामि पूजितामयोः वक्ताः पूज्यतच्छात्रमहेरणायत्रयोस्तवतमोरतस्य भारेतेनः स्वतदेवमातरस्माकङ्गमां भोयतच्चाय जनथापोजन यथाचः सुभोगस्नानस्यामि स्नानान्तरं शुद्धात्मस्यामि वृत्तान्तां सूर्याः पूयमानाः अभिचन्द्रावत्रवेणो हिरण्याभ्यस्तान् अभिनवदेवसमान् वस्त्रयुग्मं समर्पयामि अहं यज्ञं पुरुषप्रोक्षन्नो पुरुषं जातकृतः तेन देव वैजन्तासाध्यास्य उपवेदं समर्पयामि यन्त्रद्वारान्तरान् हर्षामि तपश्चाञ्जलिनैन्द्रियैकं सर्वभूतानां तानुभवपये श्रियं दिव्यश्रीपरमचन्दनं समर्पयामि दिव्यश्रीपरमचन्दनं समर्पयामि गजय परन्द्रवारोन्तपुष्णैः हादाकमनेकानि समुद्रश्चापुष्पमिते दिव्यश्री परमचंदन समर्पयामि आय नैजय परन्द्रवारोन्तपुष्णादासमनेकानि समुद्रश्च गृहामि गौरवाक्षये पूजया ओम शिवाय नमः ओम एकदन्ताय नमः ओम जगदाय नमः ओम गणिकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नाय नमः ओम गणाधिपाय नमः ओम भोगेन्द्राय नमः ओम गणाध्यक्षाय नमः ओम बालचंद्राय नमः ओम निदानाय नमः ओम मकरंदाय नमः ओम शोभकरणाय नमः ओम हेरंबाय नमः ओम कनबोधराय नमः ओम सर्वसिद्धिप्रदायकाय नमः श्री महागणाधिपतये नमः षोडशनामभिः पूजानुष्ठानपूर्वकम् आषाढ़ अथवा चुपेटेसे आगमन निश्चय परस्पतिर्भवेदिव्ये नानागन्धैर्भवाग्रेयश्चदेवानां दुःखोऽयं मृदुभुक्तां भूपमाग्रापयामि अटुच्य सर्वनिदीपानस्तानि स्वामि साध्यन्तर्वतकं मनया योदितं प्रियं गृहाणं दीपं देवाय परमात्माय ज्योतिर्नमोस्ते साक्षात् एकं दर्शयामि भवदेवान्तरं शुद्धाचरणीयं समर्पयामि नैवेद्यं पुष्पदार्पणमेन बलमुखमेन ओम भक्तवत्सवः तत्सत्समयेनमहि यो यो प्रचोदयात् सचन्द्रदर्शनानि अमृतमस्तामृतवत्सरसे श्रीमहागणाधिपतये नमः उत्तरार्धं कदलीफलस्य वरुणनिवेदय ओम नायका ओम अमायका ओम नायका ओम नायका मध्ये मध्ये बालस्यामोदाध्यानस्य स्वविष्ठाय बालोत्सवध्यायसत्याङ्गाम्बरमुनिवरैस्य पुरे नागवल्लीलयकमुक्तासुनेकन्दाम्बोधं प्रतिपुष्टां सुमुखस्यैवन्तस्य गतवगेन्द्रनायकराजपहलोम्यदुकराध्यक्ष आदिन्द्रोदानः वक्रदुष्टोपगणहेरं भक्तामुदः षोडशकानानयपठेस्मयादिविद्यालये विवाहे कार्ये सङ्घयतः सङ्ग्रामे सर्वकार्ये विश्वस्वसायकायुधेः यशोदेः प्रियं सौख्यं च देवे पुत्रान् पौत्रान् प्रपौत्रान् देवनायकावसदेन महाकायकोरिसुरप्रभा निर्विघ्नं गुरुमे देव सर्वकार्येषु सर्वाश्री महागणाधिपतये नमः वेदोक्तसमन्नमयोस्मृत्यावात्मने नमस्कारं कृप्यान्तरसाष्टाङ्ग नमस्कारं अपराधसहस्राणि क्रियन्ते अहमेकं मया दासोऽहम् इमां क्षमस्व गणाधिपासर्वापराधान् क्षमस्वं निर्वयमा मन्त्रहिनं गणाधिपाय पूर्णं मया देव परिमोक्षणया ध्यानावाहरे षोडशोपचारपूजा च भगवान् सर्वात्मनः श्री महागणाधिदेवता सुप्रीता सुप्रसन्नावृता भवन्तु श्री महागणाधिपति प्रसादं सरसाग्नामी सहस्र परमादेवी सदमूला सदाङ्कुरा सर्वगं हर्तु मे पापं दोर्वा दुस्वप्राणासिनी